नमस्ते। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। मस्कत् राष्ट्रे नूतन मेट्रो पद्धतिः आगच्छति। भारतेषु बेङ्गलूर् राज्ये त्रितल नूतन मेट्रो पद्धतिः आगच्छति च। राजस्थान राज्ये हरितवैद्युत पद्धतिः आरभते। वार्ताः सविस्तरम्। युनैटेड् अरब् एमिरेट्स् UAE राष्ट्रस्य राजधानीतः अबुधाबी नगरात् प्रमुखनगर्यां दुबाई देशं प्रति अतिवेग रैल्यानस्य सेवा प्रारभ्यते। अर्धघण्टासमयाभ्यन्तरे लक्ष्यं प्राप्नोति इति विशेषः अस्ति। राजस्थान राज्ये रित्वबिल् शक्तिसोणात् विविध अन्तर्भारतदेशेषु देशीयकेन्द्रेषु च हरितवैद्युतपद्धतिः अदानी संघः आविष्करोति। एतदर्थं 25 कोटिरूप्यकाणां समयस्य धारणापत्रे हस्ताक्षराङ्कितं च। अस्माकं भारतीयराष्ट्रं कार्बन् मुक्त राष्ट्रमिति लक्ष्यमेव अदानी संघस्य मुद्रावाक्यमिति मुख्य निर्वहणाधिकारी श्री कण्दीप् पटेल् प्रस्तावनां करोति च। बेङ्गलूरु देशस्य त्रितल मेट्रो पद्धतिः प्रवृत्तिपदे आगच्छति। भूमेः स्वायत्तीकरणप्रक्रिया समारम्भः BMRC प्रारभत। 45 किलोमीटर भूमेः लाभार्थं 15,000 कोटिरूप्यकाणाम् आवश्यकता अस्ति इति अधिकारिणः प्रस्तावनायां न्यवेदयन्। मस्कत् राष्ट्रे नूतन मेट्रो पद्धतिः प्रथमतया आगच्छति। 50 किलोमीटर दूरेषु आगतां पद्धतिं 36 निष्ठानानि सन्ति। सुल्तान हैमम नगरात् रूवी पर्यन्तं प्रथममार्गे मेट्रो आगच्छति इति वार्तापि अस्ति। धन्यवादः।